ब्रह्म। ॐ स्वस्ति न इन्द्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। पयः पृथिव्यां पयो खगेषु पयो दिशन्तरिक्षे पयोधाः पयस्वभिर्दविशासं कुमयं मा विष्णोरराटमसि विष्णोः सनव्यतन्ते विष्णो शिवरसि विष्णवोर्भुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निदेवता पातो देवता सूर्यो देवता चन्द्रमा देवता शिवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ द्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुण शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि गतो जगः। अभयं पुरुषान्नः पुरु प्रजाभ्यो भयन्नः पशुभ्यः गणानां वा गणपतिगुं हवामहे प्रियाणां वा प्रियपतिगुं हवामहे निधीनां वा निधिपतिगुं हवामहे वसो मम निगर्भधमा त्वमजासि गर्भधं मा अम्बे अम्बिकेयं बालिके न मानयति कश्चनः ससत्यत्वकः सुभद्रिकां कां वीरवासिनीं मा श्रेष्ठते लक्ष्मीश्च पत्न्या बहुराते पार्श्वे नक्षत्राणि रूपमश्विनो जातं मायिखान्निखानां मयिखाना सर्वलोकं मयिखाना। हरिः ॐ। ॐ सिद्धबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वरम् ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ सतीपुरन्दराभ्यां नमः। ॐ सतीपुरन्दराभ्यां नमः। ॐ मातृपितृचरणकमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ वासुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सर्वाभ्यां देवीभ्यां नमः। ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत् देवताभ्यो नमः। ॐ सुमुखश्चिकदन्तश्च कर्णोपरिकर्णकः लम्बोदरश्च नित्यो निगृणासो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि या पठे सूर्यादिते विद्यारम्भे विवाहे प्रदेशे विक्रमे तथा संग्रामे संकटे सेवा विघ्नस्तान्न जायते। शुक्लां वरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो पुरासुरे सर्वविघ्नहरं तस्मै गणाधिपतये नमः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरे। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेऽन्धियुगं स्मः। लाभस्तेषां जयस्तेषां सुखस्तेषां पराजयः येषां इन्द्रियबलस्यां हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो रघोर्वाणीतिर्मतिर्मम। अनन्या चिन्तयन्तो मां ते जनाः पर्युपासते तेषां युक्ताभियुक्तानां योगक्षेमं वहाम्यहम्। अस्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तं तं नित्यं भजामि शरणं हरिम्। सर्वे ख्वारम्भकार्येषु श्रेयस्ते भुवनेश्वर देवादिसन्तुनः जनार्दन। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशी गुहां गङ्गां भवानी मणिकर्णिकां। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरं सरस्वती प्रणाम्यादौ सर्वकार्यार्थसिद्धये। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं सुकृतिनो भवने। लिए।